अथ पंचविंशोऽध्यायः। हरिः ओम्। शादन्तद्भिरवकान्दन्तमूलैर्मृदम्बरस्वैस्ते गान्दगुष्ट्राभ्याग्गुसरस्वत्या अग्रजिह्वञ्जिह्वाया उत्सा दमवक्रन्देन तालुब्धा जग्गूहनुभ्यामप आस्येन बृहणमाण्डाभ्यामादित्यांश्मश्रुभिः पन्थानं भ्रुभ्यान्द्या वा पृथिवीव्रतोभ्यां विद्युदङ्कनीनकाभ्याग्गुशुक्लाय स्वाहा कृष्णाय स्वाहा। पर्जाणि पक्ष्माण्यवर्जा इक्षवो वर्जाणि पक्ष्माणि पर्जा इक्षवः भातं प्राणेनापानेन नासिके उपयाममधरेण उष्ठेन सदुत्तरेण प्रकाशेनान्तरमनुकाशेन भज्जन् निवेक्पं मूर्ध्नास्तनयत्नं निर्बाधेन शनिं मस्तिष्केण विद्युदङ्कनीनकाभ्यां कर्णाभ्याग्गुश्रोत्रगुश्रोत्राभ्यां कर्णौ ते दनीमधरकण्ठेनापः शुक्लकण्ठेन चित्तं मन्याभिरदितिगुशीर्ष्णा निर्ऋतिर्निर्जर्जल्येन शीर्ष्णा सङ्क्रोशैः प्राणान्रेक्ष्माणगुस्तुपेन मशकान्केशैरिन्द्रगुस्वपसावहेन बृहस्पतिगुशकुनिषादेन कूर्माञ्छफैराक्रमणगुस्थूराभ्यां वृक्षलाभिः कपिञ्जलाञ्जवञ्जङ्घाभ्यामध्वानं बाहुभ्याञ्जाम्बीलेन रण्यमग्निमतिरुग्भ्यां पूखणन्दोर्भ्यामश्विना वग्गुसाभ्यग्गुर्द्रगुरोराभ्याम् अग्नेः पक्षतिर्भायोर्निपक्षतिरिन्द्रस्य तृतीया सोमस्य चतुर्थ्यदित्यै पञ्चमीन्द्राण्यै षष्ठी मरुताग्गु सप्तमी बृहस्पते अष्टम्यर्झम्नो नवमी धातुर्दशमीन्द्रस्यैकादशी वरुणस्य द्वादशी जमस्य त्रयोदशी इन्द्राग्न्योः पक्षतिः सरस्वत्यै निपक्षतिर्मित्रस्य तृतीया पञ्चतुर्थी निरृत्यै पञ्चम्यग्निहोमयोः षष्ठी सर्पाणाग्गु सप्तमी विष्णोरष्टमी पूष्णो नवमी त्वष्टुर्दशमीन्द्रस्यैकादशी वरुणस्य द्वादशी जम्यै त्रयोदशी द्यावा पृथिव्योर्दक्षिणं पार्श्वं विश्वेखान् देवानामुत्तरम् मरुताग्गुस्कन्धा विश्वेखान् देवानां प्रथमा कीकसा रुद्राणां द्वितीयादित्यानां तृतीयाभ्यायोः पुच्छमग्निघो मयोर्भासदौ कृञ्चौ श्रोणिभ्यामिन्द्रा बृहस्पति ऊर्भ्यां मित्रा वरुणा वल्गाभ्यामाक्रमणगुस्थूराभ्यां बलङ्कुष्ठाभ्याम् पूखणं वनिष्ठुनान्दाहीं स्थूलगुदया सर्पान्गुदा बृहृद आन्त्रैरपोवस्तिना बृहण माण्डाभ्यां वाजिनगुषेपेन प्रजाग्गुरेतसा चाखन्पित्तेन प्रदरान् पायुना कूष्माञ्छकपिण्डैः इन्द्रस्य क्रोडोदित्यै पादस्यन् दिशाञ्जत्रवोदित्यै वसज्जीमूतः हृदयौ पशेनान्तरिक्षं पुरीततानभ उदर्जेण चक्रवाकौ मतस्ताभ्यां दिवं वृक्काभ्यां गिरीन् प्लाशिभिरुपलान् प्लेन्नावल्मीकान् क्लोमबिर्ग्लौ बिर्गुल्मान् हीराभिः स्रवन्ती ह्रदान् कुक्षिभ्याग्गुसमुद्रमुदरेण वैश्वानरं भस्मनाम् विदरेतिन्नाभ्याग्रेतगुरसेनापो जूष्णामरीचिर्विप्रुर्भिर्निहारमुख्मणा क्षीणं वसया पृह्वा अश्रुभिर्रह्दुनिर्दुघीका वीरस्ना रक्षाग्गुचित्राण्यङ्गैर्नक्षत्राणि रूपेण पृथिवीं त्वचा जुम्बकाय स्वाहा हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीन्द्यामुते माङ्गस्मै देवाय हविषाविधेम जः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव
ज ईशे अस्य द्विपदश्चतुक्पदः कस्मै देवाय हविषाविधेम जस्येमे हिमवन्तो महित्वा जस्य समुद्रगूरसया सहाहुः जस्येमाः प्रदिशो जस्य बाहू कस्मै देवाय हविषाविधेम ज आत्मदा बलदा जस्य विश्व उपासते प्रशिखं जस्य देवाः जस्य छायामृतं जस्य मृत्युः कस्मै देवाय हविषाविधेम आनो भद्राः क्रतवो जन्तुविश्वतो दब्दासो अपरीतास उद्भिदाः देवानो जधा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्यजूयतां देवानाग्गुरातिरभिनो निवर्तताम् देवानाग्गुसख्यमुपसेदिमव्ययं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वयानि विदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रिधम् अर्जमणं वरुणग्गु सोममश्विना सरस्वती नः सुभगामयस्करद तन्नो वातो मयो बुब्बातु भेखजन्तन्माता पृथिवी तत्पिताद्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतं दिष्ण्याजुवम् तमीशानं जगतस्तस्थु हस्पतिं धियं जिन्वमवसे हूमहे वयम् पूखानो जदाभेदसाम सद्वृधे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृषदश्वा मरुतः वृष्णिमातरः शुभं जावानो विदधे खुजग्मयः अग्निजिह्वा मनवः सूरचक्षसो विश्वेनो देवा अवसागमन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुवाग्गुस्तनूभिर्व्यसेमहि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा जत्रानश्चक्राजरसन्तनूनाम् पुत्रासो जत्र पितरो भवन्ति मानो मध्यारीरिखदायुर्गन्तोः आदितृद्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् मानो मित्रो वरुणो अर्जमायुरिन्द्ररेभुक्षा मरुतः परिख्यन्न जद्वाजिनो देवजातस्य सप्तेः प्रवक्ष्यामो विदधेभिर्जाणि जन्निर्निजारेक्णसा प्रावृतस्य रातिङ्ग्रेभीतां मुखतो नयन्ति सुप्राङ्गजो मिम्यद्विश्वरूप इन्द्रापूष्णोः प्रियमप्येति पाथः एकच्छागः पुरो अश्वेन भाजिना पूष्णो भागो नीयते विश्वदेव्यः अभिप्रियं जत्पुरोडाशमर्भतात्पष्टेदेनग्गुसौश्रवसाय जिन्वति जद्दविख्यमृतुषो देवयानन्तर्मानुखाः प्रजश्वन्नयन्ति अत्रापूष्णः प्रथमो भाग एति जद्दं देवेभ्यः प्रतिवेदयन्नजः होताद्वर्जुरावया अग्निमिन्धोग्रावग्राभ उत षग्गुस्तासु विप्रः तेन जज्ञेन स्वरं कृतेन स्विष्टेन भक्षणा आप्रेणध्वम् जूपव्रस्का उतजे जूपवाहश्च खालञ्जे अश्वयूपाय तक्षति जे चार्वते पचनग्गु सम्भरन्त्युतो ते घामभिगूर्तिर्न इन्वदो उपप्रागात् सुमन्मेधायि मन्मदेवानामाशा उपवीतपृष्ठः
अन्वेनं विप्रारेखयो मदन्ति देवानां पुष्टे चक्रेमा सुबन्धुम् जद्वाजिनो दाम सन्दानमर्भतो जाशीरेखन्यारशनार्जुरस्य जद्वागास्य प्रभृतमास्ये त्रेणग्गु सर्वाता ते अपि देवेक्वस्तु जदशवस्यक्रविखो मक्षिकाश जद्वास्वरौ स्वधितौ रिप्तमस्ति जद्दस्तयोः शमितृजन्नखेखु सर्वाता ते अपि देवेक्वस्तु जदुवध्यमुदरस्यापभाति ज आमस्यक्रविखो गन्धो अस्ति सुकृता तच्छमितारः कृण्वन्तु तमेधग्गुशरितपाकं पचन्तु जत्ते गात्रादग्निना पच्यमानादभिशूलन्निहतस्यावधावति मा तद्भूम्यामाश्चरिखन्मात्रेणेखु देवेभ्यस्तदुषद्भ्यो रातमस्तु जिह्वाजिनं परिपश्यन्ति पक्वञ्ज इमाहुः सुरभिर्निरेहरेति जे चार्वतो मग्गुसभिक्षामुपासत उतो ते खामभिगूर्तिर्न इन्वतु जन्यीक्षणं मांस्पचन्या उखायाजा पात्राणि जूष्ण आसेचनानि ऊक्मन्यापिधाना चरूणामङ्काः सूनाः परिभूखन्त्यश्वम् मात्वाग्निर्ध्वनयिद्धूमगन्धिर्मोखभ्राजन्त्यभिविक्तजघ्रिः इष्टं वीतमभिगूर्तं वक्रकृतं देवासः प्रतिगृह्णन्त्यश्वम् निक्रमणन्निखदनं विवर्तनं जच्च पड्वीषमर्भतः जच्च पपौ जच्च घासिञ्जघास सर्वाता ते अपि देवेक्वस्तु जदशवायव्वास उपस्त्रीणन्त्यधिवासञ्जाहिरन्यन्यस्मै सन्दानमर्भन्तं पड्वीषं प्रिया देवेक्वायामयन्ति जत्ते सादे महसा शुकृतस्य पार्ष्ण्या वाकषया वातुतोद सृचेवता हविखो अध्वरेखु सर्वाता ते ब्रह्मणा सूदयामि चतुस्त्रिगुषद्वाजिनो देवबन्धुर्बङ्क्रीरश्वस्य स्वधितिः समेति अच्छिद्रा गात्राभ्ययुना कृणोत परुःपरुरनुगुह्याभिषस्त एकस्त्वष्टुरश्वस्याभिषस्तद्वाजन्तारा भवतस्तधरेतुः जाते गात्राणां ऋतुधा कृणोमि ताता पिण्डानां प्रजुहोम्यग्नौ मात्वा तपत्प्रिय आत्मा पीयन्तं मास्वधितिस्तन्व आतिष्ठिपत्ते माते गृध्नुरविशस्तातिहाय छिद्रा गात्रान्यसिना मिथुकः न वा उ एतन्म्रियसे न रिक्ष्यसि देवां इदेहि पथिभिः सुगेभिः हरिते जुञ्जा पृखति अभूदामुपस्थद्वाजी दुरिरासवस्य सुगव्यन्नोभाजिस्वश्व्यं पुग्गुसः पुत्रां उत विश्वापुखग्गुरहिम् अनागास्त्वन्नो अदितिः कृणोतु क्षतरन्नो अश्वो वनताग्गुहविक्मन्नम् इमानुकं भुवनासीखधामेन्द्रश्च विश्वे च देवाः आदित्यैरिन्द्रः सगणो मरुद्भिरस्मभ्यम्भेखजाकरद जद्दञ्चनस्तन्वञ्च प्रजाञ्चादित्यैरिन्द्रः सहसीखधाति अग्नित्वन्नो अन्तम उतत्रादा शिवो भवाब्बरुथ्यः वसुरग्निर्वशुश्रवा अच्छानक्षिद्युमत्तमग्गुर इन्दाः तन्त्वाशो तिष्ठति दिवः सुम्नाय नूनमीमहे सखिभ्यः हरिः ॐ अग्निश्च